ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। We completed the fourth chapter, last class. Fourth chapter. Yes. The chapter you will see the famous shlokas, Yadevi Sarvabhuteshu. That was in this chapter. अथ पंचमोऽध्यायः। ॐ अस्य श्री उत्तरचरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमा शक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपम् महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। Arvind ji can start. Arvind ji followed by Sonali ji, then Siddhara ji, then Shanta ji, Geeta ji, and finally Prakash. ॐ अथ पञ्चमोऽध्यायः विनियोगः। ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानम्। Only one, Sharanji. Yeah, this one time is enough, yes. अथ पञ्चमोऽध्यायः विनियोगः। ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमा शक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपम् महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। अथ पञ्चमोऽध्यायः विनियोगः। ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपम् महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। अथ पञ्चमोऽध्यायः विनियोगः। ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषिः अनुष्टुप् छन्दः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः।
अस्य पञ्चमोऽध्यायः विनियोगः। ॐ अस्य श्री उत्तरचरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुश्चुप् छन्दः भीमा शक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः ध्यानम्। ॐ अस्य श्री उत्तरचरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमा शक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्र पाठे विनियोगः ध्यानम्। ज्ञानम् ॐ घण्टाशूलहलानिशङ्कमुसले चक्रम् धनुस्सायकम् ॐ घण्टाशूलहलानिशङ्कमुसले चक्रम् धनुस्सायकम् ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् Is your throat all right? I have a little cold, but I think otherwise it's fine. There's some differences there. Yeah. ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् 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 अस्माजैर्धदतीम् घनान्तविलसच्चीतांशुतुल्यप्रभाम् अस्ताब्जैर्दधतीम् घनान्तविलसच्चीतांशुतुल्यप्रभाम् हस्ताब्जैर्दधतीन् घनान्तविलसच्छीतां शुतुल्यप्रभाम् हस्ताब्जैर्दधतीन् घनान्तविलसच्छीतां शुतुल्यप्रभाम् हस्ताब्जैर्दधतीं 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 घनान्तविलसच्छीतां
तुल्यप्रभां हस्ताब्जैर्दधतीं घनान्तविलसत्सीतांशु तुल्यप्रभाम् हस्ताब्जैर्दधतीं घनान्तविलसच्चीतांशु तुल्यप्रभाम् हस्ताब्जैर्दधतीं घनान्तविलसच्चीतांशु तुल्यप्रभाम् हस्ताब्जैर्दधतीं घनान्तविलसच्चीतां शुतुल्यप्रभाम् हस्ताब्जैर्दधतीं घनान्तविलसच्चीतां शुतुल्यप्रभाम् गौरी देह समुद्भवां त्रिजगतामाधारभूतां पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् गौरी देह समुद्भवां त्रिजगतामाधारभूतां पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् Sharanji, we didn't do the first two lines You do together. it. We'll do together. गौरीदेहसमुद्भवान् त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादित् दैत्यार्दिनीम् गौरीदेहसमुद्भवान् त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् गौरी देहसमुद्भवां त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् गौरी देहसमुद्भवां त्रिजगतां माधारभूतां महापूर्वामत्र सरस्वतीम मनुभजे शुम्भादिदैत्यार्दिनीम् गौरी देहसमुद्भवां त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् गौरी देहसमुद्भवां त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् गौरी देहसमुद्भवां श्रीजगदामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भाति दैत्यार्दिनीं गौरी देहसमुद्भवां त्रिजगदामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भाति दैत्यार्दिनीम् गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महापूर्वामत्र सरस्वतीम् अनुभजे शुम्भादिदैत्यार्दिनीम् गौरी देहसमुद्भवां त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यादिनीम् गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यादिनीम् ज्ञानम् ॐ घण्टाशूलहलानिशङ्खमुसले चक्रं धनुस्सायकम् हस्ताब्जैर्दधतीं घनान्तविलसच्चेतांशु तुल्यप्रभाम् गौरी देहसमुद्भवां त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भाधिदैत्यार्दिनीम् ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम्
हस्ताब्जैर्दधतीं घनान्तविलसच्छीतां शुतुल्यप्रभाम् गौरीदेहसमुद्भवान् त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रन्धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलसच्छीतां शुतुल्यप्रभाम् गौरीदेहसमुद्भवान् त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलसच्छीतां शुतुल्यप्रभाम् गौरीदेहसमुद्भवां त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् ॐ शूलहलानि शङ्खमुसले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलसच्छीतां शुतुल्यप्रभाम् गौरीदेहसमुद्भवां त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलसच्छीतां शुतुल्यप्रभाम् गौरीदेहसमुद्भवां त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलसच्छीतां शुतुल्यप्रभाम् गौरीदेहसमुद्भवां त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुःसायकं हस्ताब्जैर्दधतीं गणान्त विलसच्छीतां तुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगताम् आधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् ॐ ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुषायकम् हस्ताब्जैर्दधतीं घनान्तविलसच्छीतां सुतुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगताम् आधारभूतां पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलसच्छीतां शुतुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगताम् आधारभूतां पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं घनान्तविलसच्छीतां शुतुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगतामाधारभूतां पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् ॐ घण्टाशूलहलानि शङ्खमुसले
चक्रं धनुसायकम् हस्ताब्जैर्दधतीं गणान्तविलसत् चीतां श्रुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महापूर्वामत्र सरस्वतीं मनुभजे शुम्भादिदैत्यादिनीम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुसायकम् हस्ताब्जैर्दधतीं घनान्तविलसत् चीतां श्रुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महापूर्वामत्र सरस्वतीं मनुभजे शुम्भादिदैत्यादिनीम् Here, bhaje, anubhaje, aham bhaje, that is the kriya padam. Bhaje is bhaje sevayam. Anubhaje is yayami ityartha. Aham is understood. Tama purusha ekavachanam. Aham bhaje, anubhaje, aham yayami, dhyanam karo. Dhyana dhyaya vishaya is Saraswati. Aham Saraswatim. Who is Mahapurva. Mahapurva is one word. That is why should not pause after Maha. Gauri Dega Samuttabam Tajagata Madara Bhuta Mahapurva Matra. To join with immediately is Mahapurva is one word. Mahapurvam. So Aham Saraswatim Anubhaje. Saraswati Nadi Yo Nadyaha Nadi. All the other words are qualifying Saraswati. The Shabdavad Ikarantara Saraswati. Saraswati Bhajan. Then Shumbadi Daityar Dineem. You can understand simple one. Shumbadi Daitya. They are Daityaha Raktasaha Subba Shumbaha. Daitya Dineem. Destruction. Shumba Shumba. Daitya Dineem. Asura. They are Asuras. So Samhara Kadri. So Shumba, Ashumba, Shumba, Nishumba, etc. They are Daityas, Daityan Ardayati. Next iti, Daityadini, Tam, Shumbadi, Daityadini, Mahapurvam, that one who was before, and Trajagatam, Adhara Bhutam, one who is the Adhara of this, the three focus, Trajagatam, Adhara Bhutam, Trayanam, Jagatam, Samaharaha, Trajagataha, Jagatam Adharaha, Samaharaha, the compound. Trayanam, Jagatam, Samaharaha, Tasya Adhara Bhutam, Dvigu samas. Dvigu Dvigu. Samasa. Yes, Dvigu Samasa. Dvigu Samasa, you will have numeral in the beginning. Pura Padam will be numeral. So Jagatam. So Trijagata, then Trijagatam Srilinga. Trijagatam Adhara Bhutam. Then Gauri Dega Samudbhavam. Udbhavam tas Udbhava Utpatti from the Gauri. Gauryaha Degaha Gauri Degaha Tasmat Gaurya Gauri Dehat Samit Udbhava Sa Tam Gauri Dega Samudbhavam. I worship her who has manifested from the body of Gauri Parvati. Then all these are Nitya Udati, you can easily follow. Ghananta Vilasa Shitam Sutulya Prabha. Prabha is shine. Tulya is Saman. So Shita Amshu. Amshu is Amshuman. Who is Amshuman? Moon. Amshuman is the one who has got moon. Amshuman is
not Shiva, Chandrasekhara. So Amshu, so one, we have got Sita. Sita is who? Sita, Sitaha Amshaha Yasya. Saha Sita Amshuhu. That is Chandra. Amshuban means the one who has got Chandra. That is Lord Shiva. So Sita Amshuhu is, Shu is the race, one which is cold, which is Sita, that is Chandra. Tena Tulya Prabha. The one who has got Prabha. Prabha is the shine, the glory, shine, equivalent, and as like that of the moon. So like the moon, Tulya Prabha. The one whose Prabha shine is like that of the moon. Shitamshu Tulya Prabham and Gananta Vilasat. Gananta Vilasat, Shitamshu Vilasat, then she becomes Cha, the Chakara becomes Chakara, Chatrasanti. Note, Chatrasanti. Gananta Vilasat, Shitamshu Tulya Prabham. Gana means Megaha Ityartaha. Gananta means that is thick clouds. The thick clouds that the sky, the thick clouds, there the Chandra would be shining. Right? Like that, it is shining. Ganante Vilasati. The black clouds, how the moon shines the night. Similarly, that Prabha is its radiance is like that of the moon, which shines amidst the thick black clouds in the sky. Asta Abjay Dadati. Asta is hand. Abja is up is water. So what is born of water is lotus. So her hand is compared to the lotus. So in that hand, she is holding Dadati, means Dadat is Shatranta. We will be seeing in later Shatra Pratyanta Shabda. Dadati, the one, Tritya Bhakti, the one who holds the lotus hands. What? Ganta Shula Halani. Ganta and Shula. Hala is the plow. Right? Ganta is bell. Shula is that Shula is the trident. And Hala is which the Prashakaha uses to plow the land. Hala. Flow. Parshurama uses plow. Yes. Then Shankar, conch. Musala is famous. Musala is written Gayatri Mantra, Paragi. This is Musala is or vessel. Then Chakram, Chakra, Danuhu, and Chayaka. Danuhu, Chayaka is arrow, Chapaha, arrow. Danusayakam. All these she holds her lotus hands. Tam Saraswatim Shambhadi Daityadhanim Aham Anubhaje Aham Yayavi Namaskaromi. So when we do this Dhyana Shloka, we have to imagine the Saraswati, the form of Saraswati with this. That's why in photos and all, when you see the depictions, some beautifully, some painters they present with all the descriptions how the Devi will be looking. So yeah, that's why Dhyana Shloka, just by chanting Dhyana Shloka, we focus our mind only on the Devata having all these, the form is, her form and she is holding all these weapons, etc. Weapons or flower, whatever it is. She's, all we have to imagine how many hands, etc. So many things she is holding. She cannot hold the same hand. Right? So Ganta in one hand, Shula another hand, Pala another hand. So many hands. Yes. And she is the Adhara of all the three Jagat. So therefore, she is alone who is the form of this Jagat. You have to meditate on the Saraswati. That's like Jnanam is. So then it becomes Upasana. In the same chanting will become Upasana.
with the dhyana. Otherwise, it will be just a chanting. Of course, chanting has got palam. Vasana has got more palam. Vasanayaha adhikam palam. Adrishta palam, drishta palam, both. And if it is a Vedic Upasana, it has got, of course, palam, or palam and palam mentioned in the Veda. Here it starts. Om Klim Rishiruvacha Pura Shumbanishambhabhyam Asurabhyam Sachipate Pura Shumbanishambhabhyam Asurabhyam Sachipate. ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां शचीपतेः ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां शचीपतेः Om Kleen Rishiruvacha Pura Shumbhanishubhabhyam Asurabhyam Shachipadehe. Om Kleen Rishiruvacha Pura Shumbhanishubhabhyam Asurabhyam Shachipadehe. ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां शचीपतेः ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां शचीपतेः ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां सचीपतेः ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां सचीपतेः सचीपते Om. Sorry. Sachipate. Yeah, okay. Can I go, Sharanji? Yeah, please, please. Okay. Om Klim Rishiruvacha Pura Shumbhanishubhabhyam Asurabhyam Shachipatehe Pura Shumbhanishubhabhyam Asurabhyam Shachipatehe. ॐ क्लीं ऋषिरुवाच पुरा शुम्भानिशुम्भाभ्याम् असुराभ्यां सचीपतेः ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां सचीपतेः त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात् त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात् त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात् त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात् Trailokyam Yajnabhagaಶ್ಚ Hrita Madabalashrayat. Trailokyam Yajnabhagaಶ್ಚ Hrita Madabalashrayat. त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात् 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 त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात्
ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च ऋतामदबलाश्रयात् ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च ऋतामदबलाश्रयात् ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात् ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात् ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात् ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात् ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात् ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात् ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां सचीपतेः त्रैलोक्यं यज्ञभागाश्च कृता मदबलाश्रयात् ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात् ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात् ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात् ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां सचीपतेः त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात् ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां सचीपतेः त्रैलोक्यं यज्ञभागाश्च हृता मदबलाश्रयात् ಈಗ ಧ್ಯಾನ ಶ್ಲೋಕ ಕಂಠ ಶೂಲ ಹಲ ಶಂಖ ಮುಸಲ ಚಕ್ರಂ ಧನುಹು ಸಾಯಕಂ. How many things are there? 8. So therefore she must be having 8 hands. Ashtabhuja. Ganta is 1. Ganta, shula, hala, shanka, musala. Then 6th one chakra, dhanuhu, sayakam. Ashtabhuja, Saraswati. She is holding in her 8 hands. So you will maybe picture it. She is maybe having 8 hands. Depicted like that. Okay. What is the meaning? Okay. So, Pura. Meaning of the shloka. What? Pura Shumba Nishumba Bhya. Pura is Purvam. Pura denotes time which is before Pura.
So, Shumba Nishambabhyam Asarabhyam, by Tritiya Vibhakti Vivachanam, by those two Asura, Shumba, Nishamba. Shumba Nishambabhyam, they are Asuras, Asarabhyam, Sachipati. Who is Sachipati? Indra's wife. Indra's wife is called Sachi. So we are not talking about Indra's wife. We are talking about Indra. Sachyaha patihi, Sachi patihi. Tasya Sachi patehe. So we're talking about Indra. Sachi patehe is Shashti Bhakti of Sachi pati. Sachi Shachyaha patihi, Sachi patihi. Tasya Sachi patehe. So that which belongs to Indra, Shashti Bhakti. What? Yajnabhagaha, Trilokyam, all the three, Trayanam, Lokanam, Samahara. This is also Bhikkhu compound, Bhikkhu Samasa. All the three lokas and this Yajnabhagaha. Yajnabhagaha is Yajnanam Bhagaha. That is that offerings which is given to the devas, the Yajna. That also, Rata, they are taken away. Daha, Visarga gone. Sandhi, Yatvam, Yatra Sandhi. Who, by Shumba Nishubhabhyam, Asarabhyam, Mada Bala Ashrayat. Mada Bala Shraya, Mada Bala Ashrayat. Mada is it's arrogancy, pride. Bala is force. So, Mada Bala Ashrayat. By the force, the pride and strength, all these were taken away. That which belongs to Indra. So, Trailokyam Yajnabhagaha cha Madabalashayat Asurabhyam Shumba Nishumbhabhyam Rutaha taken away. Then what happened? Tave Vasuryatam Tadvadhikaram Tataindavam Tave Vasuryatam Tadvadhikaram Tataindavam Tadvatadhikaram Tadvadadhikaram तावेव सूर्यतान् तद्वदधिकारं तथैन्दवम् तावेव सूर्यतान् तद्वदधिकारं तथैन्दवम् तावेव सूर्यतां तद्वदधिकारं तथैन्दवम् तावेव सूर्यतां तद्वधिकारं Tadvadadhikaram तावेव Tadvad सूर्यतां तद्वदधिकारं तथैन्दवम् तावेव सूर्यतां तद्वदधिकारं तथैन्दवम् तावेव सूर्यतां तद्वदधिकारं तथैन्दवम् तावेव सूर्यतां तावेव सूर्यतां तद्वदधिकारं तथैन्दवम् तावेव सूर्यतां तद्वदधिकारं तथैन्दवम् Tadvadadhikaram Tadvadadhikaram Tadvat adhikaram. It is split. Not Tadvat Dadhikaram. Okay. Tadvadadhikaram. Okay. Continue. तावेव सूर्यतां तद्वद् अधिकारं तथैन्दवम् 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 कौबेरमतयाम्यं च चक्राते वरुणस्य च कौबेरमथयाम्यं च चक्राते वरुणस्य च कौबेरमथयां यञ्च चक्राते वरुणस्य च कौबेरमथयां यञ्च चक्राते वरुणस्य च
कौबेरमथ याम्यं च चक्राते वरुणस्य च कौबेरमथ याम्यं च चक्राते वरुणस्य च कौबेरमथयां यञ्च चक्राते वरुणस्य च कौबेरमथयां यञ्च चक्राते वरुणस्य च कौबेरमथयां यं चक्राते वरुणस्य च कौबेरमथयां यं चक्राते वरुणस्य च कौबेरमथयां यञ्च चक्राते वरुणस्य च कौबेरमथयां यञ्च चक्राते वरुणस्य च कौबेरमथयाम्यञ्च चक्राते वरुणस्य च कौबेरमथयाम्यञ्च चक्राते वरुणस्य च Taveva, what is Taveva? You know Taveka? What is that? Taveva. Tau eva. Tau. They're talking about those two asuras. Tau eva, tau. Therefore, tau chakrate. Chakrate, therefore, must be what? Must be Pratama Purusha, Vivachanam, Kriyapadam. Chakre, chakrate, chakrire, Litlakara. Chakra means not wheel. This Guru Dhatu. They did. Both of them did. Chakrate. Here what they did is they took away. Tau eva chakrate. Chakriyapadam. Chakrate. You chant and I tell the meaning. तावेव सूर्यतां तद्वदधिकारं तथैन्दवम् कौबेरमतयाम्यं च चक्राते वरुणस्य च simple shloka. तावेव सूर्यतां तद्वदधिकारं तथैन्दवम् कौबेरमथयां यञ्च चक्राते वरुणस्य च तावेव सूर्यतां तद्वदधिकारं तथैन्दवम् कौबेरमथयां यञ्च चक्राते वरुणस्य च तावेव सूर्यतां तद्वदधिकारं तथैन्दवम् कौबेरमथयां यं च चक्राते वरुणस्य च तावेव सूर्यतां तद्वदधिकारं तथैन्दवम् कौबेरमथयां यं च चक्राते वरुणस्य च तावेव सूर्यतां तद्वदधिकारं तथैन्दवम् कौबेरमथयां यञ्च चक्राते वरुणस्य च तावेव सूर्यतां तद्वदधिकारं तथैन्दवम् कौबेरमथयां यञ्च चक्राते वरुणस्य च तावेव सूर्यतां तद्वत् अधिकारं तथैन्दवं कौबेरमथयां यं च चक्राते वरुणस्य च तावेव सूर्यतां तद्वत् अधिकारं तथैन्दवं कौबेरमथयां यं च चक्राते वरुणस्य च तावेव सूर्यतां तद्वद् अधिकारं तथैन्दवम् कौबेरमथयां यञ्च चक्राते वरुणस्य च तावेव सूर्यतां तद्वद् अधिकारं तथैन्दवम् कौबेरमथयां यञ्च चक्राते वरुणस्य च तावेव सूर्यतां तद्वद् अधिकारं तथैन्दवम् कौबेरमथयाम्यञ्च चक्राते वरुणस्य च तावेव सूर्यतां तद्वद् अधिकारं तथैन्दवम् कौबेरमथयाम्यञ्च चक्राते वरुणस्य च Tau shumbanishum bau adhikaram chakrate. They took away the adhikara, the power of whom is given. Surya, Suryata.
Tadvati, the same way. That is, not only Trailokya and Yajna Bhagaha were taken away, but Adhikara also, the power also. Suryatam, Yesham Adhikaram, Suryatam, with Tataindavam is, what is Tataindavam? Tataindavam is Tata Indavam, cannot be Indavam. Is it Vriddhi there? Aindavam it is. Aindava is that which of the moon. So, Aindavam. Kumali Kuberasya Idam Kuberam. What is Yamyam? Yama. Dharma Rajasya, that which belongs to Yamasya. That of the Yamas. Adhikar. So, Suryatam, that which belongs to Surya, Suryatam Adhikaram. Aindavam Adhikaram, Kuberam Adhikaram, Yamyam Adhikaram. Varnasya Adhikaram. Sya Tadvat Chakrate Tau. Those two asuras took away the Adhikara of sun, moon, Veda, then Yamadharmaraja, and then Varuna also. Taveva pavanarthim cha chakraturvanni karma cha. Taveva pavanarthim cha chakraturvanni karma cha. तावेव पवनर्धिं च चक्रतुर्वह्नि कर्म च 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 तावेव पवनर्धिञ्च चक्रतुर्वह्नि कर्म च तावेव पवनर्धिञ्च चक्रतुर्वह्नि कर्म च तावेव पवनर्धिं च चक्रतुर्वह्नि कर्म च तावेव पवनर्धिं च चक्रतुर्वह्नि कर्म च देव पवनर्धिं च चक्रतुर्वह्नि कर्म च तावेव पवनर्धिं च चक्रतुर्वह्नि कर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः. ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः. ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः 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 ततो देवा विनिर्धूता भ्रष्टराजा पराजिताः ततो देवा विनिर्धूता भ्रष्टराजा पराजिताः Not Raja, Rajyah Parajita. Rajyam. They are Rajya. deprived of their kingdom. Rashtra Rajyah Parajita. Okay. Taveva Pavanardhim. Did you read the whole shloka? No, No, Sharanji. Sharanji.
तावेव पवनर्धिं च चक्रतुर्वन्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः तावेव पवनर्धिं च चक्रतुर्वन्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः तावेव पवनर्धिं च चक्रतुर्वह्नि कर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः तावेव पवनर्धिं च चक्रतुर्वह्नि कर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः तावेव तावेव पवनर्धिं च चक्रतुर्वह्नि कर्म च ततो देवा विनिर्धूता भ्रष्टराज्यां पराजिताः तावेव पवनर्धिं च चक्रतुर्वह्नि कर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः तावेव पवनर्धिं च चक्रतुर्वह्नि कर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः तावेव पवनर्धिं च चक्रतुर्वह्नि कर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः तावेव पवनर्धिञ्च चक्रतुर्वग्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः तावेव पवनर्धिञ्च चक्रतुर्वग्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः तावेव पवनर्धिं च चक्रतुर्वह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः तावेव पवनर्धिं च चक्रतुर्वह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः तावेव पवनर्धिं च चक्रतुर्वह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः तावेव पवनर्धिं च चक्रतुर्वह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः So, तौ चक्रतुः So, चक्रतुः चक्रate we saw that चक्रतुः Kurudatu is obeyable. Right? Kurute, kurvate, kurvate, karoti, kurutaha, kurvanti. Chakrate is Atmanipati, Chakratur is Parasmaita. Litlaka. Tau Chakratuhu. Okay, same thing. They did. They didn't, they took away. Pavanardim cha. Pavanardim is Sandhi. What Sandhi? गुण Plus Sandhi. Pavana plus Riddhi. Riddhi means here Adhikara. Or Pavanasya. Riddhihi tam. Pavanardim. Similarly, Vanni Karma cha. Vanni is what? Agni. Agnehe Karma, the duty of Agni. That also they took away Tau. Therefore, all the Devas, their Adhikara, their power are taken away. Therefore, Tataha Devaha Vinirdhutaha. Vinirdhutaha means the Brashtarajyaha Parajitaha Vinirdhutaha. Or Brashtarajyaha Brashtaha Rajyaha. Brashtaha Brashtam Rajyam Yeshamte. That referring to the people, the person, the devas who have lost their kingdom. And Parajitaha, defeated. Therefore, they were Nirdutaha, means Nishkasitaha, they were driven away by these asuras. Then, what's the shloka? Srutadikarastrudashastabhyam sarve nirakritaha
हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः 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 वृद्धाधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः कृताधिकारास्त्रदशास्ताभ्यां सर्वे निराकृताः कृताधिकारास्त्रदशास्ताभ्यां सर्वे निराकृताः हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् Yes, first person. महासुराभ्यां तां देवीं संस्मरन्त्यपराजितां महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् Can I? oh sorry, yeah. No, it's okay. Go ahead. It's okay. महासुराभ्यां तां देवीं पराजितां महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् Sonali, do you want to chant? It's okay. Chant. No, it's okay. I'll join for the full one. Okay. Mahasuraabhyam tam devim Mahasuraabhyam tam devim samsmarantya parajitam Mahasuraabhyam tam devim samsmarantya parajitam. You do. Sonali. महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् हृताधिकार. Yeah, please do. हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः
महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् ऋताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् ऋताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् कृताधिकारास्त्रदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् कृताधिकारास्त्रदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् हृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् Ritadhikaraha. It's compound and Puri Samas. Ritaha Adhikaraha. Yasmat. Yebya. Yabya. Tau. Yabyam. Tau. Sorry. Yebya. Because now the Adhikara were taken away from Devas. So Ritaha Adhikaraha. Yebya te Devaha. Ritadhikaraha is a word. Those who are deprived of powers. Tridashaha, they are devas. Tridashaha is the name of devas, as we saw in the Marakosha. So Tabhyam is by those first. Shumbas Nishumbhabhyam. Everything were Nirakrit. Sarve Nirakritaha, all devas were Nirakritaha, means they were driven away, thrown away, Nishkasitaha. Then Ahaswarabhyam Nirakritaha Sarve Devaha. Then Samsmaranti, they remembered. Whom did he remember? Devim Aparajita, the one who is inconquerable, undefeatable. Devi, they remembered. Then after that, they're going to invoke her. That is the topic. I will stop here. I've sent one link to the group. See Sringeri Acharya, Jeshekha Bharati, Swamigal. He emphasizes to chant the Devi Mahatmam every day. Every day means it takes time. Only Devi Mahatmam alone we can do. All other activities we have to suspend. It takes 3 hours if we do. Really with full involvement, chanting slowly, not too fast or too slow, but enjoying each sloka. Takes time with all the acharas. After chanting every chapter, offering, doing arati. It's a full-time job. For Upasaka, those who have got this
This is a very good thing. He says that suggest instead of chanting like Vishnu Sahasranam, some people who know by heart, they just stand so fast. There is no charm in it. So this knowing the meaning and then chanting, being with the goddess. It's something. Taranji, I think this It's is something. Durga Sapta Sloki, right? Acharya Huh? also knows. Acharya, what he said is Durga Sapta Sloki, right? Durga Saptashloki or Devi Saptashati. I didn't hear properly. I think it was Saptashati. Yes, Sapta Okay. Sloki. I Sapta heard that. Sloki. He had Sloki, given yeah. a bhashyam one day. Okay. Saptashati also, if you are full-time Upasaka, then can be done. Sagastra Saptashati. Jnani Namapi Setamsi. Yeah. So stop here. ஒரே கமருது பேச முடியல. Stop here. Om Purnamadav Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavasishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Yadaksharapadadvrashtam Matrahinam Yadbhavet Tatsarvam Kshamyitam Devi Sita Parameshwari Sargabindumatrani Padapadaksharani Cha Yunani Chatriktani Kshamasva Parameshwari Om Tatsat Vargum Brahmarpanamastu. Today is Paratri, 9th day, Navami. Yes. Hari Om Ji. ಧನ್ಯವಾದः. Dhanyavada ji. ಧನ್ಯವಾದ. ಧನ್ಯವಾದ ಶರಣ್ಜಿ. Nivada Sharanji.